प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरिडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरिडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरिडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनादाय अष्टमं अनाथनादवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनादाय अष्टमं अनाथनादवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति। शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनादाय अष्टमं अनाथनाथवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनादाय अष्टमं अनाथनाथवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति। शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनादाय अष्टमं अनाथनादवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनादाय अष्टमं अनाथनादवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति। शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनाथवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरिडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनादवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरिडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनादवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरिडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनादवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनादाय अष्टमं अनाथनाथवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनादाय अष्टमं अनाथनाथवे। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्तिः। ॐ श्री सच्चिदानंद समर्थ सद्गुरु साईनाथ महाराज की जय। इति श्री साईनाथ कष्ट निवारण स्तोत्रं संपूर्णम्।